शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये ज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतपितरौ वन्दे पार्वती परमेश्वरौ। रघूणामन्वयं वक्ष्ये तनुवाग्विभवोऽपि सन्। नवं नास्ति वा? शैशवेभ्यस्तविद्यानां यौवने विषयैषिणाम् वार्धके मुनिवृत्तीनां योगेनान्ते तनुत्यजाम् प्रविभागः शैशवे अभ्यस्त विद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते तनुत्यजाम्। प्रयत्रापि किमस्ति? शैशवे अभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगेन अन्ते योगेन तनुत्यजां रघूणाम् अन्वयं वक्ष्ये। सोऽहं रघूणाम् अन्वयं वक्ष्ये। तर्हि अत्र किमुच्यते इत्युक्तौ विहित आश्रम कर्म अनुसारिणः इमे। अस्माकं चत्वारः आश्रमाः सन्ति। ब्रह्मचर्याश्रमः, गृहस्थाश्रमः, वानप्रस्थाश्रमः, सन्यासाश्रमः इति अस्ति। एते क्षत्रियाः। अतः एतेषामपि चतुर्षु आश्रमेषु एतेषाम् अधिकारः भवति। तर्हि ब्रह्मचर्याश्रमे मुख्यं किं कर्तव्यम् इत्युक्तौ विद्यार्जनं कर्तव्यम्। गुरु शुश्रूषा एवं अन्तेवासत्वम् इत्यादिकम्। एवं गृहस्थाश्रमे किं कर्तव्यम् इत्युक्तौ अतिथ्यभ्यागतानां इदं सर्वं कर्तव्यम्। अनन्तरं ब्रह्मचारिणां सन्यासिनां च पालनं कर्तव्यम् इति उच्यते। वार्धके मुनि नाम तदुत्तरं वानप्रस्थाश्रमे किञ्चित् वयः यदा वर्धते तदुत्तरं वानप्रस्थाश्रमः इति। तदानीं सर्वमपि त्यक्त्वा दम्पती मिलित्वा वने गत्वा वानप्रस्थः तत्र गत्वा उपासनादिकं कर्तव्यम्। अन्ते पुरुषाणां तावत् सन्यासाश्रमः विद्यते। अतः तेषां तावत् सन्यासाश्रमम् अनुसृत्य इदं गमनमिति। स्त्रीणां तु पुत्रस्य सकाशे स्थित्वा उपासनामार्गः इति तेभ्यः उक्तः विषयः। तत्र किमुच्यते इदानीं शैशवे अभ्यस्तविद्यानां शैशवावस्था। तर्हि शैशवावस्था, यौवनावस्था, वार्धकावस्था, अन्त्यावस्था इति चतुर्धापि विभागः कृतः। शैशवे नाम बाल्ये। शिशोर्भावः शैशवं। शिशुः नाम कः? बालकः। तस्य भावः, तस्य यत् कर्म भवति अथवा तस्य यः कालः भवति तत् शैशवम् इति उच्यते। शैशवे बाल्ये अभ्यस्तविद्यानाम् अभ्यस्तविद्याः नाम विद्याः अभ्यस्ताः नाम अधीताः विद्याः यैः ते अभ्यस्तविद्याः भवन्ति। नाम who have undergone the study of vidyas, they are अभ्यस्तविद्याः। विद्याः अभ्यस्ताः नाम अधीताः यैः ते अभ्यस्तविद्याः। अनन्तरं यौवने नाम युवावस्थायां युवन् शब्दः अस्ति खलु, युवानौ तस्मात् अण् प्रत्यये यौवनम् इति तत् सिद्ध्यति। तर्हि युवावस्थायां विषयैषिणां नाम विषयाणां नाम भोगाभिलाषिणः नाम विषयः इत्यनेन किम् अभिप्रेतम्? अत्र बाह्ये ये विषयाः सन्ति विषयाणां किं क्रियते अस्माभिः? उपभोगः क्रियते। उपभोगः नाम किं? साक्षात्कारः। विषयाणां साक्षात्कारः भवति। यथा उच्यते खलु
किं पार्थिवविषयाः के अस्मदादिशरीरम् इति उच्यते तत्रापि विषयः इत्यागच्छति तर्कसङ्ग्रहे आगच्छति शरीरेन्द्रियविषयभेदात् तर्हि विषयाणां किं प्रयोजनं what is the objective or what is the outcome of any material that is available any vishaya not only material anything is consume so by consuming what will you experience నేను ఫోన్ పే చేస్తాను నీ నెంబర్ क्या तर्हि सुखम सुखम वा दुःखम वा स्यात् किन्तु अस्माकम् इच्छा कथं भवति साधारणतया सुखम मे स्यात् इति इच्छा so everyone desires only sukham no one desires dukkham I want dukkham no one desires so तर्हि विषयैषिणः तदानीं यवावस्थायां विषयैषिणः नाम भोग अभिलाषिणः भोगः नाम सुख दुःख साक्षात्कारः तत्रापि प्रकृते अभिलाषिणः इत्युक्तं खलु that means they are desirous of अभिलाषी means who is desiring he is अभिलाषी अभिलाषा नाम desire is abhilasha so who is having desire he is abhilashi okay so he is desiring what will he desire he will desire bhoga means sukham the experience of sukham he wants to experience sukha so whatever is possible they will be doing that too in a dharmic way not adharmic vardhake munivrittinam वृद्धाप्ये मुनीनां मुनिवृत्तीनाम् इत्युक्तं मुनिवृत्तीनां नाम किं मुनिः नाम का यः ऋषि मुनि साधारणतया मौनव्रताचारी मुनिः इति उच्यते तर्हि नाम किम् अत्यन्तम् अल्पं तैः मौनव्रतादिकं तदा क्रियते ते मुनयः भवन्ति प्रायः तर्हि यथा अत्र मुनिवृत्तीनामिति अस्य अर्थः कः मुनयः ये भवन्ति ते स्वभावतः तथा भवन्ति नाम किं तेषां किमपि इदं न भवति किं सङ्कल्पं स्वीकृत्य इति न ते स्वभावतः एव ते मौनं वहन्ति यथा बहूनि वर्षाणि रमणमहर्षिः इत्युच्यते श्रुतं वा रमणमहर्षिः इति तेषामपि मौनव्रतं बहुकालमासीत् बहुकालं नाम बहुकालं नाम 20 वर्षाणि वा किमपि आदौ तावत् तैः किमपि न भाषितम् इति उच्यते तथा बहवः भवन्ति स्वयं किमर्थम् इत्युक्तौ तेषाम् इच्छा एव तत्र न ज्ञातं तैः भाषणीयम् इति किमर्थम् अपेक्षा न दृष्टा क्वापि सर्वदा तत्र समाधौ एव ते भवन्ति स्म इत्यादिकम् उच्यते तर्हि तेषां यथा वा स्वभावः आचरणमस्ति अत्र इदानीं वानप्रस्थाश्रमे ते संकल्प्य तथा आचरितुं यतन्ते so they do it with desire okay with sankalpa that I have to not talk that is why it is called mauna vratam it is a vratam for others but for real munis I mean natural munis it is not a vratam it is their natural state that they don't speak so tarhi vardhake वृद्धावस्थायां वृद्धाप्ये मुनीनां यादृशम् आचरणं तादृशम् आचरणम् एतेषां भवति अनन्तरम् अन्ते नाम अन्तिमकाले नाम किं यदा शरीरात् इदानीं प्राणः निस्सरति इति ज्ञायते तदा योगेन ते योगमार्गेण ते तनुत्यजः भवन्ति तनुत्यजः नाम किं ते शरीरं त्यजन्ति तर्हि तत्र किं कुण्डल्यादैकं यदा बन्धनं कृत्वा तत्र सहस्रावर्तनात् तत्र प्राणः आगच्छति इति कपालमोक्षः इति अस्य संज्ञा कपालमोक्षः अत्र यदि इदानीं बालाः भवन्ति पश्यामश्चेत् अत्र किं प्रायः तेषां 5 वर्षाणि यावदागच्छन्ति तावत्पर्यन्तम् अत्र मृदु भवति वेरी सॉफ्ट if you see for just born babies here it will be even you can even see the beat so they leave their prana through that sahasrara sushumna nadi or it is called a sahasrara yeah whatever atra bhavati
अतः कपालमोक्षः इति उच्यते। तर्हि तत्र तेषां प्राणः सङ्कल्पेनैव त्यजन्ति। तेषाम् एवं न भवति यत् एवम् अज्ञात्वा गतम् इति न भवति। ते सङ्कल्प्य इतः परम् अस्मिन् देहे अहं न स्थास्यामि, इदं देहं जीर्णं जातं, मम प्रारब्धं समाप्तम्, अतः अहं योगमार्गेण एव गच्छामि इति कृत्वा ते गच्छन्ति। तर्हि तद्वत् तर्हि एतेन योगेन अन्ते तनुत्यजाम् इत्यनेन योगेन इत्यनेन परमात्मध्यानेन इति अर्थः अपि उक्तः। तत्र योगः कीदृशः समाधिर्भवेत्, समाधिपर्यन्तं गन्तव्यं चेत् तत्र निधिध्यासनम् अपेक्षते। सो निधिध्यासनं नाम ध्यानं। ध्यानं कस्मिन् विषये क्रियते? कच्चित् तत्र अपेक्षते, एकं तत्र मूलम् आधारः अपेक्षते, आयतनम् अपेक्षते, तेन विना ध्यानं नैव सिद्ध्यति। तत् किं भवेत्? परमात्मा तत्र भवति। परमात्मनि तत्र मनः निधाय स एव योगः। तादृशध्यानमार्गेण ते तत्र तनुं त्यजन्ति, देहं त्यजन्ति। तर्हि एतादृशः तर्हि अनेन किं ज्ञायते इत्युक्तौ ते यथावत् धर्ममाचरन्ति, एवमेव योगेन अन्ते तनुत्यजामि इत्यनेन तेषां सामर्थ्यं ज्ञायते। यद्यपि ते राजानः अन्त्यतो गत्वा ते योगमार्गेण ते तनुं त्यक्तुम् अर्हन्ति इत्युक्तौ तेषां न केवलं पूर्वोत्तर श्लोकेषु तेषां परिपालना कौशल्यं दर्शितं। यत् किम् आपलोदय कर्मणाम् इत्यादिना द काम्पिटेन्स् आफ् देयर् एड्मिनिस्ट्रेशन् तत्सर्वं दर्शितम्। इदानीं किं तत्र योगेनान्ते तनुत्यजामि इत्यनेन किं ज्ञायते? तेषां तद्वदेव यथा नाम यथा सामाजिकजीवने सांसारिकजीवने यथा वा तेषां किं नैपुण्यमस्ति, तादृशमेव अध्यात्मजीवनेपि तेषां नैपुण्यमस्ति। सो दे आर् हाविंग बोथ द एक्सपर्टीस् इति अत्र अनेन उच्यते। शैशवे शैशवे इति भवति वा? उकारान्तश्चेत् शैशवे उकारान्तश्चेत् कथं भवति? उकारान्ते सप्तमी कथं भवति? सप्तमी किमुक्तं? शैशवे इत्यस्य अर्थः कः? बाल्यावस्थायां। तर्हि अकारान्त नपुंसकलिंग meaning. You have to remember the meaning. कस्य विशेषणमिदम्? अभ्यस्तविद्यानाम् इति। रघूणां। तर्हि रघूणाम् इति कस्मिन् लिङ्गवचनविभक्तौ भवन्ति? तर्हि तस्मिन्नेव इदमपि भवति खलु? अकारान्त पुंलिंग विद्यशब्दस्य कस्य विद्यशब्दस्य? अभ्यस्त विद्यशब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं यौवने अकारान्त नपुंसकलिंग यौवन शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं विषयैषिणां नकारान्त पुंलिंग विषयैषिण शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं वार्धके अकारान्त नपुंसकलिंग वार्धक शब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं मुनिवृत्तीनां पुल्लिङ्गः किमर्थं? नपुंसकलिङ्गः। कस्य विशेषणं? यदि विशेषणं सो रघुणाम अंदर एंद लिंगवचन विभक्ति वरकू मदिले मुनिवृत्ति शब्दस्य षष्ठी विभक्ति बहुवचनान्तं रूपं योगेन अन्ते अन्ते इति प्रकृते अन्तम् इत्यपि भवितुमर्हति। अन्तम् अन्ते अन्तानि नपुंसकलिंग अन्तशब्दस्य सप्तमी विभक्ति एकवचनान्तं रूपं तनुत्यजा
जकारान्त तनुत्यन्त किं लिंगे पुंलिंगे तनुत्यज शब्दस्य षष्ठीविभक्ति बहुवचनान्तम् तनुत्यजः तनुत्यजोः तनुत्यजाम् रघूणां खलु सर्वत्र तदेव उच्यते अतः कामन् सेन्स् अधिकम् उपेक्षते अत्र कस्य विशेषणं रघूणां तर्हि अवश्यं यत्किञ्चित् भवतु तत् सर्वमपि षष्ठी बहुवचने एव स्यात् so these are all like hacks okay तर्हि अत्र अभ्यस्तविद्यानाम् अभ्यस्ताः विद्याः यैः ते अभ्यस्तविद्याः तेषां so यद्यपि विद्याशब्दः स्त्रीलिङ्गे तथापि प्रकृते बहुव्रीहिरित्यतः तस्य पुंलिङ्गे परिवर्तनं भवति विषयैषिणां विषयाणि किं विषयस्य एषिणः विषयैषिणः इष इच्छायाम् इति धातुः विषयैषिणः तेषां विषयैषिणां मुनीनां वृत्तिरिव वृत्तिः येषां ते अत्र मुनीनां वृत्तिः मुनिवृत्तिर्न मुनीनां वृत्तिः इव वृत्तिः सो अत्र सर्वमाहत्य किं तथापि वक्तुं शक्यते मुनीनां वृत्तिः मुनिवृत्तिः मुनिवृत्तिः इव वृत्तिः येषां ते अत्र मध्यमपदलोपमपि वक्तुं शक्यते यतः इव इति शब्दः द्वितीयवृत्तिशब्दः सर्वोऽपि किं तस्य लोपः भवति इत्यतः अतः मुनीनां वृत्तिरिव वृत्तिः येषां ते मुनिवृत्तयः तेषां मुनिवृत्तीनां तनुत्यजाम् तनोः त्यक् त्यजतीति त्यक् इति वक्तव्यं तनोः त्यक् तनुत्यक् अथवा तनुं त्यजन्तीति तनुत्यजः तेषां तनुत्यजाम् तनुं त्यजन्तीति तनुत्यजः अथवा त्यजन्तीति त्यजः तनोः त्यजः तनुत्यजः अथवा तनूनां त्यजः तनुत्यजः तेषां तनुत्यजाम् इदानीं श्लोकस्य शैशवेभ्यस्तविद्यानां यौवने विषयैषिणां वार्धके मुनिवृत्तीनां योगे नान्ते तनुत्यजाम्